Namaste devotees. A very happy Sankashtahara Chaturthi to all of you. This Sankashtahara Chaturthi has come in a very auspicious and powerful yoga named Sukarma Yoga. This yoga gives success. On this auspicious day, let's listen to a very powerful Lord Ganesha mantra. By listening to this powerful mantra today with devotion for 108 times each in the morning and evening, success will be obtained and failure will not come near devotee. Difficulties will be removed and prosperity will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Shri Ganeshaya Namaha. दारिद्र्यादारुणान् मुक्तः कुबेरसम्पदं व्रजेत् फडं तोयं महामन्त्रः सार्धपञ्चदशाक्षरः। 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 दारिद्र्यादारुणान्मुक्तः कुबेरसम्पदं व्रजेत्। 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 फडं तोयं महामन्त्रः सार्धपञ्चदशाक्षरः। दारिद्र्यादारुणान् मुक्तः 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 कुबेरसम्पदं व्रजेत्। फडं तोयं महामन्त्रः सार्धपञ्चदशाक्षरः। दारिद्र्यादारुणान्मुक्तः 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 कुबेरसम्पदं व्रजेत्। फडं तोयं महामन्त्रः सार्धपञ्चदशाक्षरः। दारिद्र्यादारुणान् मुक्तः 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 कुबेरसम्पदं व्रजेत्। फडं तोयं महामन्त्रः सार्धपञ्चदशाक्षरः। दारिद्र्यादारुणान्मुक्तः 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 कुबेरसम्पदं व्रजेत्। फडं तोयं महामन्त्रः सार्धपञ्चदशाक्षरः।